ये आकाशवाणी दिल्ली है। लीजिए सुनिए माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद। मम प्रियाः देशवासिनः नमस्कारः। मन की बात कार्यक्रमे सर्वेषाम् अभिनन्दनम्। यदि भवन्तः मां पृच्छन्ति यत् मम जीवनस्य के क्षणाः अधिकतरं स्मरणीयाः चेत् अनेक घटनाः मनसि आगच्छन्ति, किन्तु अत्रापि क्षणः एकः अस्ति यः अतिविशिष्टः अस्ति। स चास्ति यदा विगतवर्षे नवंबर मासे 15 दिनाङ्के भगवतः बिरसा मुंडा वर्यस्य जन्मजयन्तीम् अभिलक्ष्य अहं तस्य जन्मस्थानं झारखण्ड राज्यस्य उलिहातु ग्रामम् अगच्छम्। एतस्याः यात्रायाः मयि महान् प्रभावः अभवत्। अहं देशस्य प्रथमः प्रधानमन्त्री अस्मि यः एतस्या पवित्रभूमेः मृत्तिकां स्वमस्तके सुशोभनाय सौभाग्यं प्राप्तवान्। तदा मया न केवलं स्वतन्त्रता संग्रामस्य शक्तिः अनुभूता, अपितु एतस्याः धरायाः शक्त्या सह योक्तुमपि अवसरः प्राप्तः। मया एतदनुभूतं यत् कथम् एकस्य संकल्पस्य पूरणाय कृतं साहसं देशस्य कोटिशः जनानां भाग्यं परिवर्तयितुं शक्नोति। सखायः, भारते प्रत्येकस्मिन् युगे कानिचित् समाह्वानानि आगच्छन्। प्रत्येकस्मिन् च युगे एतादृशाः असाधारणाः भारतवासिनः जाताः यैः एतानि समाह्वानानि सम्मुखीकृतानि। अद्य एतस्मिन् मन की बात कार्यक्रमे अहं साहसिनोः, दूरदृष्टिमतोश्च एवं विधयोः एव महानायकयोः चर्चां करोमि। एतस्य सार्धैकशततमायाः जन्मजयन्त्याः आयोजनं देशेन निर्णीतम्। अक्टोबर मासे 31 दिनाङ्के सरदार पटेल वर्यस्य सार्धैकशततमी जन्मजयन्त्याः वर्षम् आरभेत। तदनन्तरं नवंबर मासे 15 दिनाङ्कात् भगवतः बिरसा मुंडा वर्यस्य सार्धैकशततमं जन्मजयन्ती वर्षम् आरप्स्येत। एताभ्यां महापुरुषाभ्यां विभिन्नानि समाह्वानानि दृष्टानि, किन्तु उभयोः लक्ष्यम् एकमेव आसीत्, देशस्य एकता इति। सखायः, विगतेषु वर्षेषु देशेन तादृशानां महतां नायकानां नायिकानां च जन्मजयन्तीः नवीनोर्जया आयोज्य नवीनसन्ततिषु नवीनप्रेरणायाः सञ्चारः कृतः। भवन्तः स्मरेयुः यदा अस्माभिः महात्मगान्धीवर्यस्य सार्धैकशततमी जन्मजयन्ती आचरिता, तदा कियान् विशेषः अभवत्। न्यूयॉर्क नगरस्य टाइम्स् स्क्वेयर इत्यस्मात् आरभ्य अफ्रीका इति देशस्य आलघुतरग्रामं विश्वस्मिन् सर्वजनैः भारतस्य सत्याहिंसयोः सन्देशः अवगतः, पुनर्बुद्धः, तदनु च आचरितम्। आबालवृद्धाः भारतादारभ्य वैदेशिकान् यावत् सर्वेपि गान्धीवर्यस्य उपदेशान् नवीनसन्दर्भे अभिज्ञातवन्तः। नवीन वैश्विक परिस्थितिषु तान् सन्देशान् अनुभूतवन्तः। यदा अस्माभिः स्वामी विवेकानन्दवर्यस्य सार्धैकशततमी जन्मजयन्ती आचरिता, तदा देशस्य युवानः भारतस्य आध्यात्मिकं सांस्कृतिकं च सामर्थ्यं नवीन परिभाषामाध्यमेन अवगतवन्तः। एताभिः योजनाभिः वयं विश्वासम् अनुभूतवन्तः यत् अस्माकं महापुरुषाः अतीतकाले न लुप्यन्ते, अपि तु तेषां जीवनम् अस्माकं वर्तमानं भविष्यपन्थानं निर्दिशति। सखायः, भवतु नाम यत् प्रशासनेन महाविभूतीनां सार्धैकशततम्याः जन्मजयन्त्याः राष्ट्रियस्तरे आयोजनपरः निर्णयः कृतः, तथापि केवलं भवतां सहभागिता एव एतस्मिन् अभियाने प्राणसञ्चारं करिष्यति, एतत् जीवच्च विधास्यति। अहं साग्रहं भवतः सर्वान् वदामि यत् भवन्तः एतस्मिन् अभियाने सहभागिनः भवन्तु। लौहपुरुष सरदार पटेल वर्येण सम्बद्धान् स्वीयविचारान् कार्याणि च #सरदार150 इत्येतेन सह प्रसारयन्तु। धरती आबा बिरसा मुंडा वर्यस्य प्रेरणाः #बिरसामुण्डा150 इत्येतेन पदेन सह विश्वसम्मुखम् आनयन्तु। आयान्तु, वयं मिलित्वा एतम् उत्सवं भारतस्य अनेकतायाम् एकतायाः उत्सवरूपं कुर्याम।
रिक्थनिधेः विकासस्य च उत्सवं कुर्याम। मम प्रियाः देशवासिनः, भवन्तः तानि दिनानि अवश्यं स्मरेयुः यदा छोटा भीम इति कार्यक्रमस्य दूरदर्शने प्रसारणं प्रारब्धमासीत्। बालकास्तु कदापि एतं विस्मर्तुं न शक्नुवन्ति कियान् उत्साहः आसीत् छोटा भीम इति कार्यक्रमम् आदाय। भवन्तः आश्चर्यचकिताः स्युः यद् अद्य ढोलकपुर का ढोल इत्ययं न केवलं भारते एव अपितु अन्यदेशेषु अपि बालकान् आकर्षयति। तथैव अस्माकम् अन्येषामपि एनिमेटेड सीरियल्स् अर्थात् अनुप्राणितानां चलचित्राणां कृष्ण, हनुमान्, मोटू पतलू इत्येतेषामपि सम्पूर्णविश्वे प्रशंसकाः सन्ति। भारतस्य एनिमेशन कैरेक्टर्स् इत्येतानि पात्राणि, अत्रत्यानि अनुप्राणितानि चलच्चित्राणि स्वीयसामग्री सृजनशीलतयोः कारणात् समस्तविश्वे रोचन्ते। भवद्भिः दृष्टं स्यात् यत् स्मार्ट्फोन् इत्यतः आरभ्य सिनेमा स्क्रीन् इति चलचित्रपटं यावत्, गेमिंग कंसोल इत्यतः वर्चुअल रियलिटी इति यावत् अनुप्राणितप्रविधिः एव सर्वत्र अस्ति। एनिमेशन इत्येतस्मिन् जगति भारतं नवीनक्रान्तेः दिशि अस्ति। भारतस्य गेमिंग स्पेस इत्यस्यापि तीव्रगत्या विस्तारः भवति। भारतनिर्मिताः अनुप्राणितक्रीडाः एषु दिवसेषु सम्पूर्णे विश्वे लोकप्रियाः भवन्ति। कतिपयेभ्यः मासेभ्यः पूर्वं मया भारतस्य अग्रगण्याः यन्त्रक्रीडकाः मिलिताः। तदा भारतनिर्मितानां यन्त्रगतक्रीडानाम् अद्भुतसृजनशीलतायाः गुणवत्ताविषये च ज्ञातुम् अवगन्तुं च अवसरमहं प्राप्तवान्। नूनं देशे सृजनतात्मकोर्जायाः तरङ्गः प्रभवति। एनिमेशन इत्येतस्मिन् जगति मेड इन इंडिया, मेड बाय इंडियंस इत्येव प्रसृतम् अस्ति। एतद् ज्ञात्वा भवन्तः प्रसन्नाः भवेयुः यद् वर्तमाने भारतीय प्रतिभाः विदेशनिर्मितिकेन्द्रेषु प्रमुखतया भागिन्यः भवन्ति। वर्तमानकालिकं स्पाइडरमैन इति स्यात्, ट्रांसफॉर्मर्स इति वा एतयोः चलच्चित्रयोः हरिनारायण राजीवस्य योगदानं जनैः प्रशंसितम्। भारतस्य एनिमेशन स्टूडियोज डिज्नी, वार्नर ब्रदर्स इत्येतादृशाः समवायाः विश्वप्रसिद्धैः निर्मितिसमवायैः सह कार्यं कुर्वन्ति। मित्राणि, अद्य अस्माकं युवानः मूलभारतीयविषयवस्तुभ्यः यत्र अस्माकं संस्कृतेः बिम्बः अस्ति तादृशान् विषयान् सज्जीकुर्वन्ति। एतद् हि समस्तविश्वे वीक्षमाणमस्ति। एनिमेशन इत्येतेन क्षेत्रेण अद्य एकस्य एवं विधस्य क्षेत्रस्य रूपं गृहीतं यद् अन्येभ्यः समवायेभ्यः शक्तिं ददाति, यथा VR टूरिज्म इति बहुप्रसिद्धिं याति। भवन्तः वर्चुअल टूर इत्येतेन माध्यमेन अजन्ता गुहां द्रष्टुं शक्नुवन्ति, कोणार्क मन्दिरस्य वीथिषु भ्रमितुं शक्नुवन्ति, उत पुनः वाराणस्या घट्टेषु आनन्दं प्राप्तुं शक्नुवन्ति। एतत् सर्वं VR एनिमेशन परः प्रविधिः भारतीयैः विषयनिर्मातृभिः सज्जीकृतः अस्ति। VR इत्येतेन माध्यमेन एतेषां स्थानानां दर्शनस्य पश्चात् अनेके जनाः साक्षात् एतानि पर्यटनस्थलानि गन्तुम् इच्छन्ति। अर्थात् पर्यटनस्थलानां वर्चुअल टूर इत्येतेन जनमानसेषु जिज्ञासा उत्पादिता। अद्य एतस्मिन् क्षेत्रे अनुप्राणितचलच्चित्रनिर्मातृभिः सह कथाकथनकाराणां, लेखकानां, ध्वन्यङ्कनविज्ञानां, सङ्गीतकाराणां, यन्त्रगतक्रीडानिर्मातॄणां, प्रविधिकर्तॄणां, VR AR एक्सपर्ट्स् इत्येतेषामपि सततम् आवश्यकता वर्तते। अतः अहं भारतस्य यूनः कथयामि यत् स्वीयां रचनात्मकतां ते अवश्यं विस्तारयेयुः। कदाचित् विश्वस्य आगामि विश्वविख्यातम् अनुप्राणितरूपं भवतां यन्त्रेण एव उद्भवेत्, कदाचित् अग्रिमाख्यातक्रीडा भवदीया निर्मितिः एव भवेत्। शैक्षणिकानुप्राणितचलच्चित्रगतिः भवद्भिः कृतः नवाचारः महत् साफल्यं प्राप्तुम् अर्हेत। एतस्मिन् अक्टोबर् मासे 28 दिनाङ्के अर्थात् श्वः विश्वानुप्राणितदिनम् आचरिष्यते। आगच्छन्तु वयं भारतम् अनुप्राणितक्षेत्रे विश्वस्तरीयोर्जास्रोतस्त्वेन निर्मातुं सङ्कल्पं कुर्याम। मम प्रियाः देशवासिनः, स्वामी विवेकानन्दस्य अस्ति एकः सफलतामन्त्रः,
यत् कमपि एकं विचारं स्वीकृत्य तमेव विचारं स्वीयजीवनं कुर्वन्तु, तद्विषये चिन्तयन्तु, तस्यैव स्वप्नं पश्यन्तु, वस्तुतः तं विचारं जीवन्तु इति। अद्यत्वे आत्मनिर्भर भारत परम अभियानमपि सफलतायाः एतं मन्त्रम् एव अनुसरति। एतत् अभियानम् अस्माकं सामूहिक चेतनायाः अङ्गभूतमस्ति। सततं प्रतिपदं च अस्माकं प्रेरणारूपं जातमस्ति। आत्मनिर्भरता अस्माकं नीतिः एव न, अस्माकं उद्देश्यं संवृत्तमस्ति। बहूनि वर्षाणि न जातानि, केवलं 10 वर्षपूर्वतनी एव वार्ता वर्तते। तस्मिन् काले यदि कश्चन कथयति स्म यत् जटिलप्रविधेः निर्माणं भारते करणीयं, तदा अनेके जनाः विश्वासम् एव न कुर्वन्ति स्म, केचन उपहासं कुर्वन्ति स्म। परम् अद्य ते एव जनाः देशस्य सफलताम् अवलोक्य आश्चर्यान्विताः भवन्ति। आत्मनिर्भरतां प्रति अग्रेसरत् भारतं प्रति क्षेत्रम् उत्कृष्टं कार्यं करोति। भवन्तः चिन्तयन्तु, कस्मिंश्चित् काले यत् भारतं चलदूरभाषयन्त्राणां केवलम् आयातं करोति स्म, तत् भारतम् अद्यत्वे विश्वस्य द्वितीयं बृहत्तमं निर्मातृरूपं जातम्। पूर्वं विश्वस्मिन् सर्वाधिकं शस्त्रास्त्रक्रेता भारतदेशः अद्यत्वे 85 देशेभ्यः एतत् सर्वमपि विक्रीणाति। अंतरिक्ष प्रविधि क्षेत्रे भारतम् अधुना चन्द्रमसः दक्षिणकेन्द्रं यावत् प्राप्तः प्रथमः देशः जातः। अथ एकः इतोपि आत्मनिर्भरतायाः एषः अभियानरूपः विषयः अस्ति, यः मह्यं सर्वाधिकं रोचते। अधुना एतत् केवलं प्राशासनिकम् अभियानमात्रं नास्ति। अधुना तु आत्मनिर्भर भारताभियानम् एकं जनाभियानं जायमानमस्ति। वयं प्रत्येकस्मिन् क्षेत्रे उपलब्धीः अर्जयन्तः स्मः। यथा एतस्मिन् मासे लद्दाख इत्यस्य हान्ले इत्यत्र वयं एशिया द्वीपस्य सर्वथा बृहतः इमेजिंग टेलिस्कोप मैस इत्यस्य दूरदर्शी यन्त्रस्य उद्घाटनं कृतवन्तः। एतत् 43 मीटर मितम् ऊर्ध्वं स्थितमस्ति। अपि जानन्ति भवन्तः एतस्मिन् किमस्ति वैशिष्ट्यम्? एतत् भारत निर्मितमस्ति। चिन्तयन्तु, यस्मिन् स्थाने ऋणात्मकं 30 डिग्री मितं शीतमयं वातावरणं भवति, यत्र प्राणवायोः अभावः वर्तते, तत्र अस्माकं वैज्ञानिकाः अथ स्थानीयानि निर्मितिकेन्द्राणि तथाविधं कृत्वा प्रादर्शयन्, यथा एशियाद्वीपवर्तिना केनापि अन्यदेशेन न कृतम्। हानले इत्यत्र स्थितं दूरदर्शी यन्त्रं यद्यपि सुदूरवर्ति विश्वं पश्यति, परम् एतत् अस्मान् एकम् इतोपि तत्त्वं दर्शयति यत् आत्मनिर्भर भारतस्य सामर्थ्यम् इति। सखायः, अहमिच्छामि भवन्तः अपि एकं कार्यम् अवश्यं कुर्वन्तु। जायमानस्य आत्मनिर्भर भारतस्य अधिकाधिकानि उदाहरणानि, एतादृशान् प्रयासान् च प्रसारयन्तु। भवन्तः स्वीये प्रतिवेशी स्थाने कीदृशं नवाचारं दृष्टवन्तः? केन स्थानीयेन नवोद्यमिना भवन्तः सर्वाधिकाः आकृष्टाः कृता? एतत् सर्वं हैशटैग चिह्नम् उपयुज्य आत्मनिर्भरम् इनोवेशन इति पदेन सह जनसञ्चारमाध्यमेषु सूचनाः लिखन्तु, अथ आत्मनिर्भर भारत परम् उत्सवम् आचरन्तु। पर्वणाम् एतस्मिन् काले तु वयं सर्वे आत्मनिर्भर भारतस्य एतत् अभियानम् इतोपि दृढं कुर्याम। वयं वोकल फॉर लोकल इति मन्त्रं स्मरन्तः क्रयणादिकं कुर्मः। एतदस्ति नूतनं भारतं, यत्र असम्भवं समाह्वानरूपं किमपि नास्ति, यत्र मेक इन इंडिया इत्येतत् चिन्तनं मेक फॉर द वर्ल्ड इत्थं सञ्जातं, यत्र प्रत्येकं नागरिकः नवाचारकर्ता अस्ति, यत्र प्रत्येकं समाह्वानम् अवसररूपं भवति। वयं न केवलं भारतम् आत्मनिर्भरं कुर्याम, अपितु स्वदेशं नवाचारक्षेत्रे विश्वस्तरीयोर्जा स्रोतस्त्वेन दृढं कुर्याम। मम प्रियाः देशवासिनः, अहं भवतः ध्वन्यङ्करमेकं श्रावयामि। हेलो सर, नमस्ते सर। नमस्ते सर बोलिए सर। देखिए, ये जो आपने FIR नंबर मुझे सेंड किया है, इस नंबर के खिलाफ 17 कंप्लेंट्स हमारे पास। आप ये नंबर यूज कर रहे हैं? मैंने नहीं यूज करता हूँ सर। अभी कहाँ से बात कर रहे हो? सर कर्नाटका सर, वो घर में हूँ सर। ओके, इसके लिए आप अपनी स्टेट में रिकॉर्ड करवाइए ताकि ये नंबर ब्लॉक कर दिया जाए, फ्यूचर में आपको कोई प्रॉब्लम ना हो। ओके, यस सर।
अभी मैं आपको कनेक्ट कर रहा हूँ, ये आपका इन्वेस्टिगेशन ऑफिसर है, आप अपनी स्टेटमेंट रिकॉर्ड करवाइए ताकि ये नंबर ब्लॉक कर दिया जाए। ओके, यस सर, यस सर, यस सर। अब मुझे बताइएगा मैं किसके साथ बात कर रहा हूँ। अपना आधार कार्ड मुझे शो कीजिएगा, वेरीफाई करने के लिए दिखाइएगा। सर मेरे पास अभी नहीं है सर आधार कार्ड सर, प्लीज सर। फोन आपके फोन में है? नहीं सर। फोन में आधार कार्ड की पिक्चर नहीं है आपके पास? नहीं है सर। नंबर याद है आपको? सर नहीं है सर, नंबर भी याद नहीं है सर। हमने सिर्फ वेरीफाई करना है। ओके, वेरीफाई करने के लिए नहीं सर। आप डरिए ना, डरिए ना। अगर आपने कुछ नहीं किया तो आप डरिए ना। हाँ सर, हाँ सर। अगर आपके पास आधार कार्ड है तो मुझे दिखा दीजिए, वेरीफाई करने के नहीं लिए। सर, नहीं सर, मैं गांव को आया था सर, घर में है सर। ओके, कमिंग। जय हिंद। इस व्यक्ति के वन साइड वीडियो कॉल रिकॉर्ड करो एज पर द प्रोटोकॉल। ओके, एतत् ध्वन्यङ्कनं केवलं सूचनार्थं नास्ति, एतत् किमपि मनोरञ्जकं ध्वन्यङ्कनं नास्ति, एतत् ध्वन्यङ्कनं महतीं चिन्ताम् उपास्थापयत्। यः संवादः भवता अत्र श्रुतः सः डिजिटल इति अंकीय निग्रहणस्य वञ्चनायाः अस्ति। एतत् सम्भाषणम् एकस्य पीडितस्य वञ्चकस्य च मध्ये सञ्जातम्। अंकीय निग्रहणकर्तारः कदाचित् आरक्षिणः, कदाचित् सीबीआई इत्यन्वेषण अधिकारिणः, कदाचित् मादकौषध निवारक बलस्य, कदाचित् च आरबीआई इति केन्द्रीय धनागारस्य अधिकारित्वेन विभिन्न प्रकारकं कपटवेषं धारयित्वा सम्भाषन्ते। महता चात्मविश्वासेन एवं कुर्वन्ति ते। अहं मन की बात कार्यक्रमस्य बहुभिः श्रोतृभिः निवेदितोऽस्मि यदस्मिन् विषये अवश्यमेव चर्चा कर्तव्या। आगच्छन्तु, अहं भवतः कथयामि यदेतानि वञ्चकदलानि कथम् आचरन्ति। अप्येतत् अपायकरमस्ति, भवद्भिः अवश्यम् अवगन्तव्यम्, अन्येषां च कृतेपि तथैव अवगन्तव्यमस्ति। प्रथमतः ते भवतां नैज सूचनानां सङ्ग्रहं कुर्वन्ति। भवन्तः गतमासे गोवा गतवन्तः, एवं वा? भवतां पुत्री देहल्यां पठति, सत्यं वा? ते भवतां विषये तावतीः सूचनाः एकत्रीकुर्वन्ति यद् भवन्तः स्तब्धाः भविष्यन्ति। द्वितीयपणः भयास्पद परिवेश निर्माणं भवति। आरक्षिणां, शासकीय कार्यालयानां कार्यविधीनां, वैधिकानां प्रावधानानां च चर्चया ते भवन्तं दूरभाषेण एव तावन्तः भयभीतान् करिष्यन्ति यद् भवन्तः परिकल्पयितुमपि न शक्नुवन्ति। ततश्च तेषां तृतीया युक्तिः आरभते। तृतीयचरणे ते समयापीडम् आपादयन्ति यद् भवद्भिः इदानीमेव निर्णयः कर्तव्यः, अन्यथा भवतां निग्रहणं करिष्यते। एते जनाः पीडितेषु एतावन् मनोवैज्ञानिकम् आपीडनम् आपादयन्ति यदसौ भीतः जायेत। अंकीय निग्रहणस्य पीडितेषु प्रत्येकं समुदायस्य आयुर्वर्गस्य च जनाः सन्ति। एवं बहुभिः भयत्रस्तैः स्वीयानि श्रमार्जितानि लक्षाधिकरूप्यकाणि निरर्थकं प्रदत्तानि सन्ति। कदाचिदपि एतादृशाः समाकारणा आपतति चेत् तर्हि नैव भेतव्यम्। भवद्भिः ज्ञातव्यं स्यात् यत् कापि अन्वेषण संस्था दूरभाषेण वा दृश्यसमाकारणया वा एतादृशीं पृच्छां नैव आचरति। भवद्भ्यः अहम् अंकीयसुरक्षायाः चरणत्रयं सूचयामि। एतानि त्रीणि सोपानानि सन्ति: संतिष्ठन्तु, विचारयन्तु, आचरन्तु इति। समाकारणायाः आगमने संतिष्ठन्तु। आशंकिता मा स्युः, शान्ताः भवेयुः, शीघ्रतया किमपि पदं न धारयेयुः, कस्मैश्चिदपि आत्मीयां सूचनां नैव संविभाजयेयुः। यदि शक्यते तर्हि स्क्रीनशॉट इति फलकचित्रं गृहीत्वा ध्वन्यङ्कनं कुर्वन्तु। अनन्तरं द्वितीयं चरणम् आगच्छति। प्रथमं चरणमासीत् संतिष्ठन्तु, द्वितीयमस्ति विचारयन्तु इति। कदाचिदपि शासकीय संस्था दूरभाषेण एतादृशीं तर्जनां न करोति, न च दृश्यसमाकारणामाध्यमेन पृच्छामाचरति, न चैव धनयाचनं करोति। यदि भवान् आत्मानं भयभीतम् अनुभवति तर्हि अभिजानातु यत् काचिदपि समस्या अस्ति इति। एतत् प्रथमं द्वितीयं च चरणम्। अधुना तृतीयं चरणं वदामि। प्रथमचरणे मया कथितं संतिष्ठन्तु, द्वितीयचरणे अहमवदं विचारयन्तु, तृतीयपदे अहं कथयामि आचरन्तु इति।
1930 इत्येतां राष्ट्राङ्कीय सहाय्य सेवाम् आकारयन्तु। cybercrime.gov.in इत्यत्र प्रतिवेदनं कुर्वन्तु। परिवारम् आरक्षिबलं च सूचयन्तु। प्रमाणानि संरक्षितानि कुर्वन्तु चेति। प्रथमं सन्तिष्ठन्तु, ततः विचारयन्तु, पुनश्च आचरन्तु। एतानि त्रीणि सोपानानि भवतः अंकीय सुरक्षायाः रक्षकाः भविष्यन्ति। सखायः, अहं पुनः वक्ष्यामि यत् विधौ अंकीय निग्रहण सदृशी काचिदपि व्यवस्था नास्ति। केवलं कपटमस्ति, कैतवमस्ति, मृषत्वं वर्तते, वञ्चक समूहानां दुष्कृत्यमस्ति। एतादृशाः जनाः समाजस्य शत्रवः वर्तन्ते। अंकीय निग्रहणस्य नाम्ना यद् वञ्चनं चलति तस्य निवारणार्थं सर्वाणि अन्वेषणाभिकरणानि राज्यसर्वकाराणां सहयोगेन कार्यं कुर्वन्ति। एतेषु अभिकरणेषु समन्वयार्थं राष्ट्रियाङ्कीय समन्वय केन्द्रस्य स्थापना विहितास्ति। अभिकरणानां पक्षतः एतादृशानां वञ्चना दृश्यसमाकरणकर्तॄणां सहस्रशः वीडियो कॉलिंग आईडी इति निबन्धनाः अवरुद्धाः सन्ति। लक्षशः सिम कार्ड इति स्मृतिपुटानि, चलभाषयन्त्राणि, धनागारलेखाश्चापि निरुद्धाः सन्ति। अभिकरणानि स्वीयकार्यं कुर्वन्ति, परमङ्कीय निग्रहनाम्ना प्रवर्तमानानां वञ्चनानां परिहारार्थं यदावश्यकमस्ति तदस्ति जागरणं, प्रत्येकं नागरिकस्य प्रबोधनं। येऽपि जनाः एतादृशेन अंकीय प्रवञ्चनेन पीडिताः सन्ति तैः अधिकाधिकैः जनैः साकं विषयेऽस्मिन् चर्चितव्यम्। भवन्तः अस्य अवबोधनस्य कृते #SafeDigitalIndia इत्यस्य प्रयोगं कर्तुमर्हन्ति। अहं विद्यालयेभ्यः महाविद्यालयेभ्यश्च अध्यर्थयामि यद् अंकीयवञ्चनां विरुध्य अभियाने छात्रान् अपि समावेशयन्तु। समाजे सर्वेषां प्रयासैः एव वयम् अस्य आह्वानस्य साम्मुख्यं कर्तुं शक्नुमः। मम प्रियाः देशवासिनः, अस्माकं बहवः विद्यालयछात्राः सुलेखविषये प्रभुतां रुचिं धारयन्ति। एतेन अस्माकं हस्तलेखः स्वच्छः, सुन्दरः, आकर्षकश्च जायते। अद्यत्वे जम्मूकाश्मीरे अस्य उपयोगः स्थानीयसंस्कृतिं जनप्रियां कर्तुं विधीयते। अनन्तनागस्य फिरदौसा बशीरवर्या सुलेखस्य विशेषज्ञा अस्ति। सुलेखस्य माध्यमेन चैषा स्थानीयसंस्कृतेः अनेकान् पक्षान् उद्घाटयति। फिरदौसवर्यायाः सुलेखप्रविधिना स्थानीयजनाः, विशेषतः युवानः आकृष्टाः वर्तन्ते। एतादृश एव प्रयासः उधमपुरस्य गोरीनाथवर्यः अपि कुर्वन् अस्ति। 100 वर्षप्राचीनेन सारंगी इति वाद्ययन्त्रेण असौ डोगरा संस्कृतेः दायस्य च विविधरूपाणां संरक्षणे संलग्नः वर्तते। सारंगीस्वरैः असौ स्वीयाः संस्कृतिसम्बद्धाः पुराकथाः, ऐतिहासिकवृत्तानि च संयोज्य रोचकतया प्रस्तौति। देशस्य विभिन्नेषु भागेष्वपि भवन्तः असाधारणजनान् द्रष्टुमर्हन्ति ये सांस्कृतिकदायानां रक्षणार्थं पुरस्सरन्ति। डी वैकुण्ठं महोदयः प्रायशः 50 वर्षेभ्यः चेरियाल लोककलां लोकप्रियां कर्तुं संलग्नः अस्ति। तेलंगाना सम्बद्धायाः अस्या कलायाः प्रसारस्य एषः प्रयासः अद्भुतः वर्तते। चेरियाल चित्राणां रचना प्रक्रिया अति विशिष्टा अस्ति। एषा सारणरूपा भवति, कथाश्च प्रस्तौति। एताभिः अस्माकम् ऐतिहासिकाः पौराणिकाश्च प्रसङ्गाः सम्मुखी भवन्ति। अनेन वयं स्वीय इतिहासस्य पौराणिककथानां च सम्पूर्णं दर्शनम् अवगच्छामः। छत्तीसगढ़े नारायणपुरस्य बुटलूराम माथुरावर्यः अबूझमाड़िया जनजातेः लोककलानां संरक्षणे निरतः वर्तते। असौ विगतेभ्यः 4 दशकेभ्यः अस्मिन् कार्ये संलग्नः अस्ति। तस्य कला बेटी बचाओ बेटी पढ़ाओ स्वच्छ भारतं चेत्यादिभिः अभियानैः जनसंयोजनं विधातुमपि अतीव प्रभाविनी सिद्धा। सखायः, साम्प्रतं वयं काश्मीरोपत्यकाभ्यः छत्तीसगढ़स्य वनानि यावत् विकीर्णमानानाम् अस्माकं कला संस्कृतेः नित्यनूतनवर्णानां प्रसारविषये चर्चां कुर्वन्तः आस्म। परमेषा चर्चा अत्रैव न विरमते। अस्मदीयानाम् एतासां कलानां सुगन्धः सुदूरं प्रसरति।
विश्वस्य अनेकेषु देशेषु जनाः भारतीयकलासंस्कृतिभ्यां मन्त्रमुग्धाः जायन्ते। यदाहं भवतः उधमपुरे प्रतिध्वन्यमानस्य सारङ्गिवाद्यस्य विषये कथयन् आसं तदा मया स्मृतं यत् कथं सहस्राधिक किलोमीटर दूरं रूसदेशस्य याकुत्स्क नगरे भारतीयकलानां मधुरध्वनिः गुञ्जायते। कल्पयतु, शिशिरस्य अपराह्नं 0-65 न्यूनतरं तापमानं, परितः श्वेतहिमकम्बलः प्रसृतः अस्ति। तत्र चैकस्मिन् नाट्यगृहे प्रेक्षकाः मन्त्रमुग्धाः भूत्वा महाकवेः कालिदासस्य अभिज्ञानशाकुन्तलमिति संस्कृतनाटकस्य मञ्चनं पश्यन्ति। अपि भवन्तः चिन्तयितुम् अर्हन्ति, विश्वस्य शीतलतमे याकुत्स्क नगरे भारतीयसाहित्यस्य उष्णत्वम्। एषा कल्पना नास्ति, अपि तु सत्यमस्ति। सत्यं यदस्मान् सर्वान् गर्वेण आनन्देन च पूरयति। सखायः कतिपयसप्ताहपूर्वम् अहं लाओस् देशं गतवान् आसम्। नवरात्रिसमयः आसीत्। तत्र च मया किञ्चित् अद्भुतम् अवलोकितम्। तत्र स्थानीयाः कलाकाराः लाओस् देशस्य रामायणं फलकफलमिति प्रस्तुवन्ति स्म। तेषां नेत्रेषु सा एव भक्तिः, स्वरेषु च तदेव समर्पणम् आसीत् यद् रामायणं प्रति अस्माकं मनस्सु वर्तते। तथैव कुवैत देशेपि अब्दुल्लाह अल बारूनेन रामायणमहाभारतयोः अरबी भाषायाम् अनुवादः विहितोऽस्ति। एतत् कार्यम् अनुवादमात्रं नास्ति, अपि तु द्वयोः महासंस्कृत्योः मध्ये सेतुरूपं वर्तते। तस्यैषः प्रयासः अरब जगति भारतीयसाहित्यस्य नूतनावबोधं विकासयति। अन्यं प्रेरणास्पदम् उदाहरणं पेरूतः अस्ति। एर्लिंडा गार्सिया तत्रत्यान् युवजनान् भरतनाट्यं शिक्षयति। तथैव च मारिया वाल्देजः ओडिसी नृत्यस्य प्रशिक्षणं प्रयच्छति। एतासां कलानां प्रभावेण दक्षिण अमेरिका क्षेत्रस्य अनेकेषु देशेषु भारतीयशास्त्रीयनृत्यानाम् आकर्षणं परिव्याप्तमस्ति। सखायः वैदेशिकधरायां भारतसम्बद्धानि एतानि उदाहरणानि भारतीयसंस्कृतेः अद्भुतं सामर्थ्यं प्रदर्शयन्ति। एतन्निरन्तरम् अखिलविश्वम् आकर्षयति। यत्र यत्र कला तत्र तत्र भारतम्, यत्र यत्र संस्कृतिः तत्र तत्र भारतम्। अद्य अशेष विश्वस्य जनाः भारतं ज्ञातुमिच्छन्ति, भारतस्य जनान् ज्ञातुमिच्छन्ति इति कृत्वा भवतः सर्वान् अनुरुन्धे यद् आत्मनः परिवेशे एतादृशं कमपि सांस्कृतिकम् उपक्रमं #कल्चरल ब्रिजेस् इत्युपरि अवश्यं संविभाजयन्तु। एतादृशानाम् उदाहरणानां विषये वयं मन की बात इत्यत्र अग्रेपि चर्चां करिष्यामः। मम प्रियाः देशवासिनः, देशस्य अधिकांशभागेषु शीतर्तुः आरब्धः अस्ति, परं सौष्ठवं प्रत्यनुरागः, फिट इंडिया चेत्यस्य भावः कस्मिन्नपि समये परिवर्तितः न भवति। यः सौष्ठवं प्रति अभ्यस्तः भवति, असौ शैत्यम्, उष्णत्वं, वर्षां वा किमपि न गणयति। अहं प्रसन्नोऽस्मि यद् भारते जनाः अधुना सौष्ठवं प्रति अतीव जागृताः सन्ति। भवन्तः अपि अवलोकयन्तः स्युः यद् भवतां परिवेशवर्तेषु उद्यानेषु जनानां संख्या वर्धमाना अस्ति। उद्याने विहरतः योगं च कुरुतः वृद्धान्, यूनः, परिवारांश्च दृष्ट्वा मम मनसि आनन्दः भवति। अहं स्मरामि यदाहं योगदिवसे श्रीनगरे आसं तदा वर्षायां सत्यामपि बहवः जनाः योगाभ्यासस्य कृते समागताः आसन्। कतिपयदिनपूर्वं श्रीनगरे आयोजिते मैराथन इति धावनस्पर्धायामपि मया सौष्ठवं प्रति उत्साहः अनुभूतः। फिट इंडिया इत्यस्य एषा भावना अधुना जनान्दोलनं भवति। सखायः, अहमेतदपि दृष्ट्वा प्रसन्नोऽस्मि यदस्माकं विद्यालयाः अधुना बालकानां सौष्ठवं प्रति अधिकावधानं कुर्वन्ति। फिट इंडिया स्कूल आवर्स इत्यपि अद्वितीयः उपक्रमः अस्ति। विद्यालयाः स्वीयस्य प्रथमकालांशस्य सदुपयोगं भिन्नानां सौष्ठवकार्याणां कृते कुर्वन्ति। अनेकेषु विद्यालयेषु केषुचित् दिनेषु बालकेभ्यः योगाभ्यासः उपपाद्यते। केषुचित् दिनेषु एरोबिक्स इति व्यायामस्य सत्राणि भवन्ति। केषुचित् च दिनेषु क्रीडाकौशलस्य विषये कार्याणि विधीयन्ते। केषुचित् दिनेषु
खो खो कबड्डी सदृशानां पारंपरिक क्रीडानाम् आयोजनं क्रियते। एतेषां प्रभावः अपि अतीवाद्भुतः अस्ति। विद्यालये उपस्थितिः वर्धते, बालानाम् अवधानम् एधते, मनोविनोदश्च जायते। सखायः अहं स्वास्थ्यस्य एताम् ऊर्जां सर्वत्र पश्यामि। मन की बात कार्यक्रमस्य बहुभिः श्रोतृभिः मम कृते स्वीयानुभवाः प्रेषिताः सन्ति। केचन जनाः तु अतीव रुचिकरान् प्रयोगान् आचरन्ति। यथा एकम् उदाहरणं परिवारसौष्ठवहोरायाः अस्ति, यस्यानुसारं परिवारः प्रतिसप्ताहान्ते होरावधिं कुटुम्बसौष्ठवस्य कृते समर्पयति। अन्यः दृष्टान्तः स्वदेशीयानां क्रीडानां पुनरुत्थानस्य अस्ति, येन अनेके परिवाराः स्वीयसन्ततीः पारंपरिकक्रीडाः पाठयन्ति अभ्यासयन्ति च। भवन्तः अपि स्वीयसौष्ठवचर्चायाः अनुभवान् एक्सपीरियंस #FitIndia इत्यत्र अवश्यं संविभाजयन्तु। अहं देशवासिनां कृते एकाम् आवश्यकीं सूचनामपि दातुमिच्छामि। वर्षेऽस्मिन् अक्टोबरस्य 31तमे दिवसे सरदार पटेल महोदयस्य जयन्त्या सहैव दीपावल्याः पर्वः अपि आपतति। वयं प्रतिवर्षम् अक्टोबर मासे 31तमे दिने राष्ट्रिय एकता दिवसे रन फॉर यूनिटी इत्येकतायै धावनायोजनम् आचरामः। दीपावल्याः कारणेन समयेऽस्मिन् रन फॉर यूनिटी इत्यस्य आयोजनम् अक्टोबरे 29 तिथौ मंगलवासरे भविता। मम आग्रह अस्ति यद् अस्मिन् भवन्तः अधिकाधिकसंख्यायां भागं गृह्णन्तु। राष्ट्रैक्यस्य मन्त्रेण सह सर्वत्र सौष्ठवस्य मन्त्रमपि प्रसारयन्तु। मम प्रियाः देशवासिनः, समयेऽस्मिन् मन की बात इत्यत्र एतावदेव। भवन्तः स्वीयां प्रतिक्रियाम् अवश्यं प्रेषयन्तु। एषः उत्सवानां समयः अस्ति। मन की बात श्रोतृभ्यः धनतेरस, दीपावली, छठ पूजा, गुरु नानक जयंती इति सर्वेषां पर्वणां हार्दिक्यः शुभकामनाः विलसन्तु तराम्। भवन्तः सोत्साहम् उत्सवान् आचरन्तु। सहैव च वोकल फॉर लोकल इति स्थानीयोत्पादानां प्रयोगमन्त्रमपि स्मृतौ धारयन्तु। प्रयासं कुर्वन्तु यत् पर्वणां समयेऽस्मिन् भवन्तः गृहेषु स्थानीयापणकानां पैण्यम् अवश्यम् आनयन्तु इति। पुनरेकवारम् आगामि पर्वणां कृते भवतां सर्वेषां कृते बहुशः वर्धापनम्। धन्यवादः। अभी आप माननीय प्रधानमंत्री श्री नरेंद्र मोदी के मन की बात का संस्कृत अनुवाद सुन रहे थे। ये कार्यक्रम आकाशवाणी के दिल्ली केंद्र से प्रसारित किया गया।